ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः इति श्रीमद्भागवतमहापुराणम् अष्टमस्कन्धः अथ त्रयोदशोऽध्यायः। श्रीशुक उवाच मनुर्विवस्वतः पुत्रः श्राद्धदेव इति श्रुतः सप्तमो वर्तमानो यः तदपत्न्यानि मे शृणु इक्ष्वाकुर्णभगश्चैव दृष्टः शर्यातिर्येव च नरेष्यन्तोत्तनाभागः सप्तमोदिष्ट उच्यते करुषश्च पृषद्रश्च दशमो वसुमान् स्मृतः मनुर्वैवस्वतस्यैते दशपुत्राः परन्तप आदित्या वसवो रुद्रा विश्वे देवा मरुद्गणाः अश्विना वृभवो राजन् इन्द्रस्तेषां पुरन्दरः कश्यपो अत्रिर्वसिष्ठश्च विश्वामित्रोत गौतमः जमदग्निर्भरद्वाज इति सप्तर्षयः स्मृताः। अत्रापि बहवत् जन्म कश्यपाददितेरभूत् आदित्यानामवरजो विष्णुर्वामनरूपदृक् संक्षेपतो मयोक्तानि सप्तमन्वन्तराणि ते भविष्यान्यत वक्ष्यामि विष्णो शक्त्यान्वितानि च विवस्वतश्च द्वे जाये विश्वकर्मसुते उभे संज्ञा छाया च राजेन्द्र ये प्रागभिहिते तव तृतीयां वडवाम्येकै तासां संज्ञासुतास्त्रयः यमो यमी श्राद्धदेवः छायायाश्च सुतान् शृणु सावर्णिस्तपति कन्या भार्या संवरणस्यया शनैश्चरस्तृतीयो भूत् अश्विनो वडवात्मजो अष्टमेन्तरायाते सावर्णिर्भविता मनुः निर्मोकविरजस्काध्याः सावर्णितनया नृप तत्र देवासु तपसो विरजामृतप्रभाः तेषां विरोचनसुतो बलिरिन्द्रो भविष्यति तद्वे मां याचमानाय विष्णवे यः पदत्रयं राधम् इन्द्रपदं हित्वा ततः सिद्धिमवाप्स्यति योऽसौ भगवता बद्धः प्रीतेन सुतले पुनः निवेशितोऽधिके स्वर्गाद् अधुनास्ते स्वराढिव कालवो दीप्तिमान् रामो द्रोणपुत्रः कृपस्तथा ऋष्यशृङ्गः पितास्माकं भगवान् बादरायणः इमे सप्तर्षयस्तत्र भविष्यन्ति स्वयोगतः इदानीमासते राजन् स्वे स्व आश्रममण्डले देवगुह्यात् सरस्वत्यां सार्वभौम इति प्रभुः स्थानं पुरन्दरात् धृत्वा बलये धास्यधीश्वरः नवमो दक्षसावर्णिः मनुर्वरुणसम्भवः भूतकेतुर्दीप्तकेतुः इत्याद्यास्तत्सुता नृप पारामरीचिगर्भाध्या देवा इन्द्रोऽद्भुतस्मृतः द्युतिमत्प्रमुखास्तत्र भविष्यन्त्यर्षयस्ततः आयुष्मतोऽम्बुधारायां ऋषभो भगवत्कला भविता येन सम्राद्धां त्रिलोकीं वोक्ष्यते अद्भुतः दशमो ब्रह्मसावर्णिः उपश्लोकसुतो महान् तत्सुता भूरिशेनाध्या हवीष्मत्प्रमुखा द्विजाः हवीष्मान् सुकृतिः सत्यो
जयो मूर्तिस्तदा द्विजाः सुवासनविरुद्धाद्या देवा शम्भुः सुरेश्वरः विश्वक्सेनो विशूच्यां तु शम्भोः सख्यं करिष्यति जातस्वांशेन भगवान् गृहे विश्वसृजो विभुः मनोर्वै धर्मसावर्णिः एकादशमात्मवान् अनागतास्तत्सुताश्च सत्यधर्मादयो दश विहङ्गमाः कामघमा निर्वाणरुचयः सुराः इन्द्रश्च वैतृतस्तेषां ऋषयश्चारुणादयः आर्यकस्य सुतस्तत्र धर्मसेतुरिति स्मृतः वैधृतायां हरेरंशः त्रिलोकीं धारयिष्यति भविता रुद्रसावर्णी राजन् द्वादशमो मनुः देववान् उपदेवश्च देवश्रेष्ठादयः सुताः ऋतधामा च तत्रेन्द्रो देवाश्च हरितादयः ऋषयश्च तपोमूर्तिः तपस्व्याग्निद्रकादयः स्वधामाख्यो हरेरंशः साधयिष्यति तन्मनोः अन्तरं सत्यसहसः सोनृताया सुतो विभुः मनुस्त्रयोदशो भाव्यो देवसावर्णिरात्मवान् चित्रसेन विचित्राढ्या देवसावर्णि देहजाः देवासु कर्मसूत्राम संज्ञा इन्द्रो धिवस्पतिः निर्मोकतत्त्वदर्शाढ्या भविष्यन्त्यऋषयस्तधां देवहोत्रस्य तनय उपहर्ता दिवस्पतेः योगेश्वरो हरेरंशो बृहत्यां सम्भविष्यति मनुर्वा इन्द्रसावर्णिः चतुर्दशमयेष्यति उरुगम्भीरबुद्ध्याढ्या इन्द्रसावर्णिवीर्यजाः पवित्राश्चाक्षुषा देवाः शुचिरिन्द्रो भविष्यति अग्निर्बाहु शुचिशुद्धो माघधात्यास्तपस्विनः सत्रायनस्य तनयो बृहद्भानुस्तदा हरिः वितानायां महाराज क्रियातन्तून्वितायिता राजंश्चतुर्दशैतानि त्रिकालानुगदानि ते प्रोक्तान्येभिर्मितः कल्पो युगसाहस्रपर्ययः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे मन्वन्तरानुवर्णनं नाम त्रयोदशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः इति श्रीमद्भागवतमहापुराणम् अष्टमस्कन्धः अथ चतुर्दशोऽध्यायः। राजोवाच मन्वन्तरेषु भगवन् यथा मन्वाधयस्त्विमे यस्मिन् कर्मणि येन नियुक्तास्तद्वदस्व मे। ऋषिरुवाच मनुवो मनुपुत्राश्च मुनयश्च महीपते इन्द्रासुरगणाश्चैव सर्वे पुरुषासनाः यज्ञाधयो याः कथिताः पौरुष्यस्तनवो नृप मन्वादयो जगद्यात्रां नयन्त्याभिः प्रचोदिताः चतुर्युगान्ते कालेन ग्रस्तान् श्रुतिगणान् यथा तपसा ऋषयो पश्यन् यतो धर्मः सनातनः ततो धर्मं चतुष्पादं मनवो हरिणोदिताः युक्ता सञ्चारयन्ध्यग्धा स्वे स्वे काले महीं नृप पालयन्ति प्रजापाला यावदन्तं विभागशः
यज्ञभागभुजो देवा ये च तत्रान्विताश्च तैः इन्द्रो भगवता दत्तां त्रैलोक्यश्रियमूर्जिताम् भुञ्जानपाति लोकान् स्त्रीन् कामं लोके प्रवर्षति ज्ञानं चानुयुगं भ्रूते हरिसिद्धस्वरूपदृक् ऋषिरूपधरः कर्मयोगं योगेशरूपदृक् सर्गं प्रजेशरूपेण दस्यून्हन्याद् स्वराड्वपुः कालरूपेण सर्वेषाम् अभावाय पृथग्गुणः स्तूयमानो जनैर्येभिः मायया नामरूपया विमोहितात्मभिर्नानाधः शनैर्न च दृश्यते एतत् कल्पविकल्पस्य प्रमाणं परिकीर्तितं यत्र मन्वन्तराण्याहुः चतुर्दश पुराविदः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे चतुर्दशोऽध्यायः। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।